सर्वमंगलमांगल्यं देवीं सर्वार्थसाधिकां शरण्यां सर्वभूतानां नमामो भूमिमातरम् सच्चिदानन्दरूपाय विश्वमङ्गलहेतवे विश्वधर्मैकमूलाय नमोऽस्तु परमात्मने विश्वधर्मविकासार्थं प्रभो संघटितावयम् शुभामाशि समस्मभ्यं देहि तत्परिपूर्तये अजेयमात्मसामर्थ्यं सुशीलं लोकपूजितं ध्यानं च देहि विश्वेश ध्येयमार्गप्रकाशकम् समुत्कर्षोऽस्तु नो नित्यं निःश्रेयससमन्वितः तत्साधकं स्फुरत्वन्तः रुधिरौ रतमुज्ज्वलम् विश्वधर्मप्रकाशेन विश्वशान्तिप्रवर्तके हिन्दुसङ्घटनाकार्ये ध्येयनिष्ठास्तिरास्तु नः संघशक्तिर्विजेत्रीयम् कृत्वा स्मद्धर्मरक्षणम् परमं वैभवं प्राप्तुं समस्तास्तु तवाशिषः त्वदीये पुण्यकार्येऽस्मिन् विश्वकल्याणसाधके त्यागसेवाव्रतस्यायं कायो मे पततु प्रभो विश्वधर्म की जय।